திருச்சிற்றம்பலம். தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி. ஸ்ரீஹாலாஷ்ய மகாத்மியம் 29வது அத்தியாயம் பார்க்க போகிறோம். இந்த அத்தியாயத்தில் சிவபெருமான் ஒரு அந்தன பெண்ணிற்கு உதவி செய்கிறத பற்றி பார்க்க போகிறோம். இது பகவானுடைய 23வது லீலை. ஏகோனத்ரிம்ஷோऽध्यायः अगस्त्यः यया भूसुरकन्याया लीलयार्तिं हरोहरत् तां लीलां सुन्दरेशस्य वक्ष्यामुनिपुङ्गवाः मधुरायां द्विजः कश्चित् अभूताचारतत्परः विरूपाक्ष इति ख्यातः सर्वविद्याविशारदः सुव्रता नाम तस्यासीत् पत्नी पङ्कजलोचना सततं भर्तृशुश्रूषम् अकरोत्प्रियवादिनी तया सह विरूपाक्ष पुत्रा भावात्वरतानि च शाम्भवानि विशिष्टानि विधिनैवाकरोन्मुदा संस्नाय हेमपद्मिन्यां स तया प्रतिवासरं नत्वा देवीं सुमीनाक्षीं हालाशेषं च भक्तितः गौरीरूपं हृदि ध्यात्वा तद्बीजं मनसा स्मरन् सब्धमातृसमीपस्थः शाकरोत् दुष्करं तपः सुमीनाक्षिपतिशम्पुस्तयोर्भक्त्या सुविस्मितः गर्तुं वरप्रदानं समुद्युक्तकृपानिधिः जन्मान्तरकृतान्होभिः पुत्रसम्पद्विहीनयोः तयोः सद्गुणसंयुक्तां पुत्रीमेवाददाशुभाम् तल्लब्ध्वा कन्यकारत्नं सर्वलक्षणसंयुतं सन्तोषां पुदिमग्नौ तावभूतामधिकश्रियौ कन्यकानामधेयं पित्रा गौरीति कल्पितम् अवर्गतक्रमात् कन्या यथा चन्द्रकला तथा पञ्चमे वत्सरप्राप्ते गौरी सा परिसृण्डति विरूपाक्षं समाधिस्थं देवताचार्यसन्निभं पितरं प्रीतमनसं मन्त्रसिद्धिसमन्वितं प्रणम्य प्रार्थयामास शक्तिपादसमन्विता गौरीः तथोपदिश मे धर्मं भवता परिशीलितं येन संसारदुःखानि नश्येयुरखिलानि च इति कन्यावच श्रुत्वा विरूपाक्षोऽधिविस्मितः प्रसन्नलिङ्गानुमेयेन शक्तिपातेन योग्यतां पुत्र्या भूत्वा अद्यन्तः हृष्टश्चतुर्वर्गफलप्रदं महापापहरं सत्यस सर्वापद्मपञ्जनक्षमं सर्वसिद्धिकरं सत्यं धर्मं वक्तुं प्रचक्रमे विरूपाक्षः अयि पुण्यनिधि पुत्री सद्धर्म प्रोच्यते मया महामाया जगद्धात्री सच्चिदानन्दरूपिणी सर्वविद्यालया शम्भोर् आहो पुरुषिका पुरा गौरी नाम्ना तस्य वामे सदा अस्तेऽनुग्रहायया तस्या बीजं जगद्बीजं बीजं तद्भोगमोक्षयोः लक्ष्मीवान्याति देवीभिर्विष्णुब्रह्मादिदैवतैः सिद्धगन्धर्वयक्षाद्यैः समस्तैः सज्जनैरपि सधारते तमार्याणां हृदकाशेष्वस्थितं सच्चिदानन्दरूपं यत्परं ब्रह्म परात्परं गौरीबीजमिति प्रोक्तं शृणुवत्से तदुत्कृतिं सत्स्वरूप शिवाकारो हकारो धर्मदः परः
चिताकार शिवाकारो रेपः सर्वार्थदायकः आनन्द उपयोरैर्यादिकारः सर्वकामदः बिन्दुनादौ ततस्थौ भवेता मोक्षधावुभौ चतुर्वर्गफलानां च सिद्ध्यर्थं जगतामिदम् गौरीबीजमिति प्रोक्तं सर्वसम्पत्करं परं ऋषिष्टु दक्षिणमूर्तिः गायत्री छन्द उच्यते देवता महती गौरी सच्चिदानन्दरूपिणी ह्रां ह्रीमित्यादिभिः बीजैः षडङ्गं परिकल्पयेतु एकाक्षरमिदं बीजम् अध तद्ध्यानमुच्यते महाकाशस्यापि हेतोर्हृदाकाशस्य मध्यमे सुधासागरसंवित रत्नद्वीपे सकल्पके माणिक्यमण्डपे भद्र पीडे तोरणराजिते पद्मपीठोपरिष्टातु निषण्णस्याम्बिकापतेः पाशाङ्कुशाभयवारा पाणिपद्मैर्विराजतः सदा दारुण्यसौन्दर्य सागरस्य जगत्प्रभोः काञ्चनभास्य कामरे अङ्गे देवीं निवासिनीं तरुणारुणकोद्याभां करुणामृतसागरां द्विनेत्रां द्विभुजां देवीं पीनोरुजगनस्तनां भुजाभ्यां दक्षवामाभ्यां तदधीमरुणाभुजं हेमकुम्भं सुधापूर्णं चिन्तामणिविराजितं कुमारो दक्षवामास्तौ गजानन षडाननौ आलोक्य याद्यन्तमुदिताम् अरुणां परधारिणीं गौरीं शम्भोर्मूर्तिमतीं करुणामिति चिन्तय ध्यात्वानेन प्रकारेण जपध्वं सर्वसिद्धये लक्ष्यमात्रेण सालोक्यं सामीप्यं स्यात् विलक्षतः त्रिलक्षतस्तु सारूप्यं चतुर्लक्षजपात्सुते सायोज्ययाज्ञं च कैवल्यं प्रयच्छति वराम्बिका गुरुपतिष्ठमात्रं तद्बीजं सर्वार्थसिद्धितं तद्बीजेनोपचारैश्च ध्यानत्यैस्ताम प्रपूजय जपादशांशक्रमतः स्वासान्तेन च दर्पणं होमं ब्रह्मणभुक्तिं च कुरु मन्त्रस्य सिद्धये इति पुत्रे विरूपाक्ष उपदेश्य महामनं पुनः समाधिसंयुक्तः सुबुद्भाषणनिश्चलाः अथ तस्य सुता गौरी सिद्धशुद्धिसमन्विता गौरीबीजं महामन्त्रं साधयामास सर्वदा अथाष्टवर्षदेशीयां कन्यमालोक्य स द्विजः कस्मै ध्येयमयेष्येति बहुचिन्ता समन्वितः गृहागतश्चेत्य कश्चित् ब्रह्मचारी यदृच्छया तस्मै धातुं निशिकाय कन्यां सुन्दररूपिणे ततः कदाचित् भिक्षार्थं ब्रह्मचारी तु सुस्वरैः रम्यमुच्चैरुच्चरन् सन्नाम्नायं तद्गृहं गतः द्विजस्तुतं निरीक्ष्यात रूपाध्यायेन मोहितः अपृष्ट्वा कुलगोत्रादीन् कन्यकां सोदकं ददौ तस्य जाया बान्धवाश्च समागत्य क्रुधान्विताः अभर्सयन् विरूपाक्षं कपोल अङ्गुलिस्तोदनैः अपृष्ट्वा कुलगोत्रादीन् किमस्मै कन्यकामदाः गृहस्थानां तु मध्ये त्वं मूढोऽसीति पुनः पुनः रूपलावण्यभाग्याद्वा सुगोत्राद्वा सुविद्यया सुन्दरेश धिया वात प्रान्त्या वा किमदास्तुताम् इत्युक्त्वा पृष्टवन्तस्ते वंशादीन् ब्रह्मचारिणः गोत्रं शूद्रं च नक्षत्र मूर्ध्वपुण्ड्रं क्रमेण सह
स्वकीयं ब्रह्मचारी सावधत्यन्तविस्मितः। ते निरूप्य विरुद्धत्वं मुदिता बान्धवास्तदा किञ्चित्केतं च सम्प्रापुर्ऊर्ध्वपुण्ड्रस्य धारणात् सन्निपाते गुणानां तु दोष एकस्थिरोदते। ते सर्व इति निश्चित्य व्युतर्वैवाहिकक्रियाम् श्रीमद्वाद्यौतकं भूरि धनं पुत्रे ददो द्विजः तां धनं च समादाय सम्प्रीतः सन् द्विजात्मजः पितरो समीपमहमद् बहुबन्धुसमेतयोः पुत्रं देशान्तरगतं क्रुधोत्वाहं समागतं दृष्ट्वा मुमुदिरे सर्वे पित्राद्या बान्धवा वृषं शिवभक्तश्रुतेत्येषा स्वश्वा नैव त्रुताश्नुषा नैवा भूत्वाङ्गमनकायैः सङ्घोष्यां ब्रह्मचारिणः भिक्षार्थं तद्गृहं प्राप्ता वैष्णवा एव नेतरे शिवभक्ताय विप्राय कदा भिक्षां तदाम्यहम् इति सञ्चिन्त्य वसति स्नुषा गौर्या अनुग्रहात् जिह्वाग्रे वर्तते तस्या गौरीबीजं निरन्तरं सपुत्रपाण्डवौ स्वश्रूषस्वसुरो ग्राममन्दिकं कल्याणार्थं गतो त्यक्त्वा शिवभक्तात्मजां वधूम् अत्रान्तरे सुन्दरेशो द्विजवेषधरो अन्धिकं स्नुषायाः प्राप्य कल्याणे भिक्षान्ते हुति चोक्तवान् उद्धूलनं त्रिपुण्ड्रं च ददानं शुभ्रवाससम् असिधिवृद्धमतुलमुज्ज्वलद्ब्रह्मतेजसं सालोक्य सहसा नत्वा प्रीत्या प्रत्युत्तरं ददौ स्वामी स्वश्रुर्गता ग्रामं पिधाय द्वारकं भृटं मन्दिरेऽस्मिन् तण्डुलाद्यं बहिष्ठन्नैव विद्यते मन्नाथैवं सति मया किं कार्यं कथय प्रभो एवमुक्त्वा द्विसुतं प्राह ब्राह्मणपुङ्गवः अभूतद्विवृद्धद्वारं प्राप्य पवरकं मुदा दण्डुलं भिन्नमुद्घाट्यं समाधाय पसासु च तथा करिष्येत्युक्त्वा जवात्वारपथं गता तद्दृष्ट्वोद्घाटितद्वारं वृषं प्रीतिसमन्विता तण्डुलं मुद्गभिन्नं च दुग्धं तदि च शर्कराम् आज्यं फलानि पक्वानि समाधाय पशक्षणात् राम्ये च कदलीपत्रे निधायानं सुसंस्कृतं भोजयामास तं वृद्धं श्रीराजतदि संयुतं भोजनान्तरं विप्रश षोडशाब्दाकृतिर्बभौ चित्रमेतत् समालोक्य कन्या सा कम्पिता स्थिता अस्मिन्नवसरे श्वश्रुर्द्वारदेशम् उपागता कपोडोत्काडनं सत्यः कुर्विति सावदत् श्वश्रुवाक्यं समाकर्ण्य युवानं तं विलोक्य च भीत्या निश्चलतां प्राप चित्रघेव द्विजात्मजा बलात्कारेण सा श्वश्रुत् अर्धलं पादघाततः भग्नीकृत्य कवाटं च विवृतं सहसा व्यदत् तथा त्यक्त्वा यौवनं च शैशवं परिगृह्य सः स्वल्पतल्पगतो भूत्वा मनोहरवपुर्धरः निधाय पाणियुगलात् पाताङ्गुष्ठं निजानने द्विजात्मजामुखं प्रेक्ष्य मन्दस्मितम् अदाकरोत् श्वश्रुक्रुद्धा पृच्छति स्म कस्यायं तनयश्नुषे ते बद्धतोऽयमिति सा दतो प्रत्युत्तरं मुदा श्रीदेवीति वधू काचिदिमं पश्येति सत्वरं स्वल्पतल्पे निधायैवं व्रजति स्म सभद्रुका अन्यदीयशिशुं किं त्वं पश्यसीति प्रपर्स्यतां तस्या हस्तगतं कृत्वा तं शिशुं सुमनोहरं
सपेटेनावडुं तस्या द्रुतं बद्धावधिवेगतः शिशुना च श्नुषं श्वश्रूस् शिक्षेपाङ्गणतो बहिः नात्र गन्तव्यमित्युक्त्वा पिधाय त्वारगं धृतं गृहमत्यम् अनुप्राप्य सुखेनास्ते स्म तां विना सहस्तस्तः शिशुर्वक्त्रम् आलोक्यात्यन्तसुन्दरं गौरीबीजं हृदि ध्यात्वा तस्थो विद्यां शुशातसा शिशुशङ्करवेष सन्नारोग्य वृषवाहनं गौरीरूपधरं कृत्वा तामादाय द्विजात्मजाम् जनानां पश्यतां मध्ये देवदेवों परं ययौ आश्चर्यमेतत्ताश्चर्यम् एतदित्येव भाषिणः सर्वे जनान् समालोक्य विस्मितास्तस्तुरम्भरं द्विजगण्यां प्रशसं सन्तस्तत्स्वश्रुवं स्मशभन्ति ते त्रयोविंशातुलीलेयं द्विजगण्यार्तिहारिणी सकृच्छ्रुता वा पठिता सर्वेषामार्तिहारिणी। इति श्रीस्कान्दे महापुराणे अगस्त्य संहितायां हालास्यमाहात्म्ये द्विजगण्यार्तिहरणं नाम 39. नमः पार्वतीपतये हर हर महादेवा तेन्नाडुடைய சிவனே போற்றி எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி. ஓம் நம சிவாய. திருச்சிற்றம்பலம்.